ఓం నమో భగవతే వాసుదేవాయ. ఏకశ్లోకి నారాయణీయం. శ్రీమన్నారాయణీయంలోని అస్మిన్ పరాత్మన్ శ్లోకం. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు. అస్మిన్ పరాత్మన్ అనుపాద్మకల్పే త్వం మిథ్యముత్థాపిత పద్మయోనిః అనంత భూమామరోగరాశిం నిరుంధివాతాలయవాస విష్ణు.
अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो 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 अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो
अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं
निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं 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 निरुन्धिवातालयवास विष्णो
अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवासविष्णो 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 अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं
निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु
अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णु। ओम नमो भगवते वासुदेवाय।